ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामावित्र्यावतु गुरुब्रह्मा गुरुर्विष्णुर्गुरुदेवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये वागीसाद्यास्सु मनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्या स्युः तं नमामि गजाननं। शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात्। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं। गोष्पदीकृतवारासिं मशकैकृतराक्षसं रामायण महामालारत्नं वन्दे नीलात्मजम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशम् अक्षहन्तारं वन्दे लङ्काभयङ्करम्। आमिषीकृतमार्ताण्डं गोष्पदीकृतसागरं तृणीकृतसग्रीवम् आञ्जनेयं नमाम्यहं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहुम् अरविन्ददलायुधाक्षं रामं निशाचरविनाशकरं नमामि। वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम्। अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं वरदादिभिः परिवृतं रामं भजे श्यामलं। वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वदलयोः वायव्यादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलं। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीगुरुभ्यो नमः। हरिः ओम्। सेनापतीन् पञ्चशतु प्रमापितान् हनूमता सानुचरान् सवाहनान् समीक्ष राजा समरोद्धतोन्मुखं कुमारमक्षं प्रसमैक्षताग्रतः। सतस्य दृष्ट्वर्पणसम्प्रचोदितः प्रतापवान् काञ्चनचित्रकार्मुकः समुत्पपादाद सदस्युरीरितो द्विजातिमुख्यैर्हविषेव पावकः। ततोन्महान् बालदिवाकरप्रभं प्रतप्तजाम्बूनदजालसन्ततं रथं समास्थाय ययौ सवीर्यवान् महाहरिं तं प्रति नैरुतर्षभः। ततस्तपःसङ्ग्रह सञ्चयार्जितं प्रतप्तजाम्बूनदजालशोभितं पताकिनं रत्नविभूषितध्वजं मनोजवाष्टाश्वरैः सुयोजितं सुरासुरादृष्ट्य मसङ्गचारिणं रविप्रभं व्योमचरं समाहितं। सतूनमष्टासि निबद्धबन्धुरं यथाक्रमावेशितशक्तितोमरं विराजमानं प्रतिपूर्णवस्तुना सहेमदाम्ना शशिसूर्यवर्चसा दिवाकराभं रथमास्थितस्ततः। स निर्जगामामरुतुल्यविक्रमः सपूरयन् खं च महीं च साचलां तुरङ्गमातङ्गमहारथस्वनैः बलैः समेतैः सहितोरणस्थितं समर्थमासीनमुपागमत्कपिं सतं समासाद्य हरिं हरीक्षणो युगान्तकालाग्निमिव प्रजाक्षये अवस्थितं विस्मितजातसम्भ्रमः समैक्षताक्षो बहुमानचक्षुषा। सतस्य वेगं च कपेर्महात्मनः पराक्रमं चारुषु पार्थिवात्मजः विधारयन् स्वञ्च बलं महाबलो हिमक्षये सूर्य इवाभिवर्धते। स जातमन्युः प्रसमीक्ष्य विक्रमं स्थिरं स्थितः संयति दुर्निवारणं समाहितात्मा हनुमन्तमाहवे प्रचोदयामास शरैस्त्रिभिः सितैः। ततः कपिं तं प्रसमीक्ष्य गर्वितं जितश्रमं शत्रुपराजयोर्जितम् अवैक्षताः स समुदीर्णमानसः सबानपानिः प्रगृहीतकार्मुकः सहेमनिष्काङ्गदचारुकुण्डलः
समाससादासु पराक्रमः कपिं तयोर्बभूव प्रतिमः समागमः सुरासुराणामपि सम्भ्रमप्रदः ररास भूमिर्न तताप भानुमान् ववौ न वायुः प्रचचालचालः कपेः कुमारस्य च वीक्ष संयुगं ननाद च द्यौरुदधिश्च सुक्षुभे ततः स वीरः सुमुखान् पतत्रिणः सुवर्णपुङ्खान् सविशा निवोरगान् समाधि संयोग विमोक्ष तत्त्ववित् सरानधः त्रीन् कपिमूर्ध्न्यपातयत् सतैर्मूर्ध्नि समं निपातितैः क्षरन्न स्नुग्धिग्ध विवृतलोचनः नवोदितादित्य निभस्सरांसुमान् व्यराजरादित्य इवांसुमालिकः ततः प्लवंगाधिपमन्त्रितः सत्तमः समीक्षतं राजवरात्मजं रणे उदग्रचित्रायुधचित्रकार्मुकं जहर्ष चापूर्यत चाहवोन्मुखः समन्दराग्रस्त इवांशुमालिको सवृद्धकोपो बलवीर्यसंयुतः कुमारमक्षं सबलं सवाहनं ददाह नेत्राग्निमरीचिभिस्तदा ततः सबानासनचित्रकार्मुकः सरप्रवर्षो युधिराक्षसाम्बुधः शरान्मुमोजासु हरीश्वराचले बलाहको वृष्टिमिवाचलोत्तमे ततः कपिस्तं रणचण्डविक्रमं विवृद्धतेजो बलवीर्यसंयुतं कुमारमक्षं समीक्ष संयुगे नदादहर्षाद्घनतुल्यविक्रमः सबालभावाद्युतिवीर्यदत्पितः सवृद्धमन्युक्षतजोपमेक्षणः समाससादा प्रतिमं कपिं रणे गजो महाकूपमिवावृतं तृणैः सतेन बाणैः प्रसभं निपातितैः चकारनादङ्घननादनिस्वनः समुत्पपातासु नभः समारुतिः भुजोरुपविष्टे भुजोरुविक्षेपण घोरदर्शनः समुत्पतन्तं समभिद्रव बली सराक्षसानां प्रवरप्रतापवान् रधिश्रेष्ठतमः किरणसरैः पयोधरः शैलमिवास्म वृष्टिभिः सतान् सरांस्तस्य हरिर्विमोक्षयन् चचारवीरः पथिवायुसेविते शरान्तरे मारुतवद्विनिष्पतन् मनोजवः संयति चण्डविक्रमः तमात्तबाणासनमाहनोन्मुखं खमास्तृणन्तं विशिखैः सरोत्तमैः अवीक्षताक्षं बहुमानचक्षुषा जगामचिन्तां स च मारुतात्मजः ततः सरैर्भिन्नभुजान्तरः कपिः कुमारवीरेण महात्मना नदन् महाभुजः कर्म विशेषतत्त्ववित् विचिन्तया मासरणे पराक्रमम् आबालवद्बाल दिवाकरप्रभाः करोत्यदिं कर्म महान् महाबलः न चास्य सर्वाहव कर्मशोभिनः प्रणापने मे मतिरत्र जायते अयं महात्मा च महांश्च वीर्यतः समाहितश्चातिसहश्च संयुगे असंशयं कर्म गुणोदयादयं सनागयक्षैर्मुनिभिश्च पूजितः पराक्रमोत्साह विवृद्धमानसः समीक्षते मां प्रमुख अगतस्थितः पराक्रमो हृष्य मनांसि कम्पयेत् सुरासुराणामपि शीघ्रगामिनः न खल्वयं नाभिभवेदुपेक्षितः पराक्रमो ह्यस्य रणे विवर्धते प्रमापनं त्वेव ममाद्य रोचते न वर्धमानोऽग्निरुपेक्षितुं क्षमः इति प्रवेगं तु परस्य तर्कयन् स्वकर्मयोगं च विधाय वीर्यवान् चकारवेगं तु महाबलस्तदा मतिं च चक्रेस्य वधे महाकपिः सतस्य ता नष्टहयान् महाजवान् समाहितान् भारसहान् विवर्तने जघानवीरः पथिवायुसेविते तलप्रहारैः पवनात्मजः कपिः ततस्थलेनाभिहतो महारथः सतस्य पिङ्गाधिपमन्त्रिनिर्जितः प्रभग्ननीडः परिमुक्तकूबरः
पपात भूमौ हतवाजिरम्बराद् सतं परित्यज्य महारथो रथं सकार्मुकः खड्गधरः खमुत्पदान् तपोभियोगादृशिरुग्रवीर्यवान् विहाय देयं मरुतामिवालयं ततः कपिस्तं विचरन्तमम्बरे पतत्रिराजा निलसिद्धसेविते समेत्य तं मारुततुल्यविक्रमः क्रमेण जग्राह स पादयोर्धृढं सतं समाविध्य सहस्रशः कपिः महोरगं हृष्य इवाण्डजेश्वरः मुमोच वेगात् पितृतुल्यविक्रमो महीतले संयति वानरोत्तमः सभग्नबाहुरुकटीशिरोधरः क्षरन्नसृग्निर्मधि तास्तिलोचनः सभग्नसन्धिप्रविकीर्णबन्धनो हतक्षितौ वायुसुतेन राक्षसः महाकपिर्भूमितले निपीड्यतं चकार रक्षोऽधिपतेर्महद्भयं महर्षिभिश्चक्रचरैर्महाव्रतैः समेत्य भूतैश्च सयक्षपन्नगैः सुरैश्च सेन्द्रैः वृषताज विस्मयैः अरे कुमारे सकपिर्निरीक्षितः निहत्य तं वज्रिसुतोपमप्रभं कुमारमक्षरं क्षतजोपमेक्षणः तदेव वीरोऽभिजगामतोरणं पृथक्क्षणः काल इव प्रजाक्षये। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 47 सर्गः। एतत्फलं रामचन्द्रार्पणमस्तु। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षदपर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अधनाः सधनाः सन्तु जीवन्तु शरदां शतं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनं शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा स याति ब्रह्मणस्थानं ब्रह्मणा पूज्यते सदा। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवर्ष्यामो हृदयस्थो जनार्दनः। मङ्गलं कौसलेन्द्राय महनीय गुणाब्धये चक्रवर्तितनूजाय सार्वभौमाय मङ्गलम् अमृतोत्पादने दैत्यान् घृतो वज्रधरस्य यद् अदितिर्मङ्गलं प्रादात् तत्ते भवतु मङ्गलम्। त्रीन् विक्रमान् प्रक्रमतो विष्णोरमत तेजसः यदासीन् मङ्गलं रामदत्ते भवन्तु मङ्गलम्। अतवः सागराद्वीपा वेदा लोकादिशश्च ते मङ्गलानि महाबाहो दिशन्तु तव सर्वदा। वेद वेदान्त वेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम्। विश्वामित्रान्तरङ्गाय मिथिलानगरीपतेः भाग्यानां परिपाकाय भव्यरूपाय मङ्गलम्। पितृभक्ताय सततं भ्रातृभिः सह सीतया नन्दिताखिललोकाय रामभद्राय मङ्गलम्। त्यक्तसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वयमिनां धीरोदाराय मङ्गलम्। सौमित्रिणा जानक्या चापबाणासिधारिणे संसेव्याय सदा भक्त्या स्वामिने मम मङ्गलम्। दण्डकारण्यवासाय खण्डितामरशत्रवे गृध्रराजाय भक्ताय मुक्तिदायास्तु मङ्गलम्। सादरं सबरीदत्तफलमूलाभिलाषिणे सौलभ्यपरिपूर्णाय सत्त्वोद्रिक्ताय मङ्गलम्। हनुमत्समवेताय हरीशाभीष्टदायिने वालिप्रमदनायास्तु महाधीराय मङ्गलम्। श्रीमते रघुवीराय सेतुल्लङ्घितसिन्धवे जितराक्षसराजाय रणधीराय मङ्गलम्। विभीषणकृते प्रीत्या लङ्काभीष्टप्रदायिने सर्वलोकशरण्याय रामचन्द्राय मङ्गलम्। ब्रह्मादिदेवसेव्याय ब्रह्मण्याय महात्मने जानकी प्राणनाथाय रघुनाथाय मङ्गलम्। यन्मङ्गलं सहस्राक्षे सर्वदेव नमस्कृते वृत्रनाशे समभवत्तत्ते भवतु मङ्गलम्। यन्मङ्गलं सुवर्णस्य विनता कल्पयत्पुरा अमृतं प्रार्थयानस्य तत्ते भवतु मङ्गलम्। आसाद्य नगरीं दिव्यामभिषिक्ताय सीतया राजाधिराजराजाय रामभद्राय मङ्गलम्। मङ्गलाशासनपरैः मताचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि।
ఏతత్ఫలం రామచంద్రార్పణమస్తు. మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. హరి ఓం.